श्री गणेशाय नमः। श्री शारदा गुरुभ्यो नमः। ओम अथ सर्पसूक्तः। स्वप्नाधिकरणे सर्वं निष्पापय जनम् आसूर्यमन्यान् स्वापयाव्यो उषं जाग्र्यमहम् अजगरो नाम सर्पः सर्पिरविशो महान् तस्मिन् हि सर्पस्सुदितस्ते नत्वा स्वापयामसि सर्पः सर्पो अजगरः सर्पिरविशो महान् तस्य सर्पा सिन्धवस्तस्य गाधमशीमहि कालिको नाम सर्पो नवनागसहस्रबलः यमनह्रदेहसो जातो वो यो नारायणवाहनः यदि कालिकदूतस्य यदि काः कालिकाद्भयात् जन्मभूमिमतिक्रान्तो निर्विशो याति कालिकः आयाहीन्द्रपतिभिरीळतेभिर्यज्ञमिमन्ना भागधेयं जुषस्व तृप्तां जहुतुर्मातुलस्येव योषा भागस्ते पैतृश्वसेयी वपामिव यशस्करं बलवन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव संकीर्णनागाश्वपतिर्नराणां सुमङ्गल्यं सततं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविष उच्यते तस्य सर्पस्य सर्पत्वं तस्मै सर्प नमोऽस्तु ते एदोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदस्कृतं तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानानां ये वा वनस्पतेन एवावटेषु शेरते तेभ्यः सर्पेभ्यो नमः नमोऽस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अंतरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः उग्रायुधा प्रमितनप्रवीराः मायाविनो बलिनो मिच्छमानाः ये देवानसुराः पराभवन्तांस्त्व वज्रेण मघवन्निवारय। हरिः ओम् श्रीकृष्णार्पणमस्तु।